एकश्लोकी नवग्रहस्तोत्रम् आरोग्यं प्रददातु नो दिनकरः चन्द्रो यशो निर्मलं भूतिं भूमिसुतः सुधांशुतनयः प्रज्ञां गुरुर्गौरवं कान्यः कोमलवाग्विलासमतुलं मन्दोमुदं सर्वदा राहुर्बाहुबलं विरोधशमनं केतुः कुलस्योन्नतिम् श्रीमध्वादिराजपूज्यचरणाविरचितं नवग्रहस्तोत्रम् भास्वन्मे भासयेत्तत्त्वं चन्द्राश्चाह्लादकृत् भवेत् मङ्गलो मङ्गलं दद्यात् बुधश्च बुधदां दिशेत् गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत् शनिश्च सम्प्रापयतु केतुः केतुं जयेर्पयेत् राहुर्मे राहयेद्रोगं ग्रहाः सन्तु करग्रहाः नवं नवं ममैश्वर्यं दिशन्त्वेते नवग्रहाः शने दिनमने सूनो स्वने गगुणसन्मने अरिष्टं हर मे भीष्टं कुरु मा कुरु सङ्कटं हरेरनुग्रहार्थाय शत्रूणां निग्रहाय च वादिराज यदि प्रोक्तं ग्रहस्तोत्रं सदा पठेत् इति श्रीमद्वादिराजपूज्यचरणाविरचितं नवग्रहस्तोत्रं सम्पूर्णम्। पीडाहरण नवग्रहस्तोत्रम् ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्तानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेज जगतां भयकृत् सदा वृष्टिकृद्दृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महाभक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी इति पीडाहरण नवग्रहस्तोत्रं सम्पूर्णम्। सूर्यः शौर्यमथेन्दुरुच्च पदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च कुरुतां शुक्रं सुखं शंशनिः राहुर्बाहुबलं करोति विपुलं केतुः कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु भवतां सर्वे प्रसन्नाग्रहाः जपाकुसुमसंकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं
सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तन्नमामि शनैश्चरम् अर्धगायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसंकाशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रो विघ्नशान्ति भविष्यति फलश्रुतिः नरनारी नृपाणां च भवेत् दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पेटाः तस्कराग्निसमुद्भवाः ताः सर्वा प्रशमं यान्ति व्यासो ब्रूते न संशयः इति नवग्रहस्तोत्रं सम्पूर्णम्। श्री नवग्रहमङ्गलाष्टकम् भास्वानर्कसमिच्च रक्तगिरणसिंहाधिपः काश्यपो गुर्विन्द्वोश्च कुजस्य मित्रमरिखस्त्रिस्तः शुभौ प्राङ्मुखः शत्रुर्भार्गवसौरयोः प्रियगुणः कालिङ्गदेशाधिपः मध्ये वर्तुलमण्डले स्थितियुतः कुर्यात् सदा मङ्गलम् चन्द्रः कर्कटकप्रभुस्सितरुचिः चात्रेयगोत्रोद्भवः चाग्नेये चौदरश्रगो परमुखः गौर्यर्चया तर्पितः षट्सप्ताग्निदशाद्यशोभनफलः अशत्रुर्बुधार्कप्रियः सौम्यो यामुणदेशपर्णज समित् कुर्यात् सदा मङ्गलम् भौमो दक्षिणदिक्त्रिकोणनिलयो अवन्तीपतिः खातिरः प्रीतो वृश्चिकमेषयोरधिपतिः गुर्वर्कचन्द्रप्रियः ज्ञारिषट्त्रिशुभप्रदश्च वसुधा दाता गुहाधीश्वरः भारद्वाजकुलोद्भवो ऋणरुचिः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्मुखः समिधपामार्गोत्रिगोत्रोद्भवः बाणेशानगतः सुकृद्रविसितो वैरीकृतानुष्णुरुक् कन्यायुग्मपतिर्दशाष्टमचतुः षण्नेत्रगः शोभनो विष्णुराधनतर्पितो मगधपः कुर्यात् सदा मङ्गलम् जीवश्चोत्तरतिङ्मुखोत्तरककुब् जातोऽङ्गिरो गोत्रतः पीतोऽश्वत्थसमिच्च सिन्ध्वतिपतिः चापर्क्षमीनाधिपः सूर्येन्दुक्षितिजप्रियसितबुधारातिः समो भानुजे सप्तापत्यतपोर्थकः शुभकरः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजस्सितरुचिः पूर्वाणनः पूर्वदिक् काम्बोजाधिपतिस्तुला वृषभपश्चौदुम्बरैस्तर्पितः सौम्यार्क्योः सुकृदम्बिका स्तुतिवशात् प्रीतोऽर्कचन्द्राहितो नारी भोगकरः शुभो भृगुसुतः कुर्यात् सदा मङ्गलम् सौरिः कृष्णरुचश्च पश्चिममुखः सौराष्ट्रपः काश्यपः नाथः कुम्भमृगर्क्षयो प्रियसुकृत् शुक्रज्ञयोर्गृध्रगः षट्त्रिस्तः शुभदो शुभो तनुगतिः चापाकृतौ मण्डले सन्तिष्ठन् चिरजीवतादिफलदः कुर्यात् सदा मङ्गलम्
राहुर्बर्बरदेशपो निरृतौ कृष्णाङ्कशूर्पासनो यां याशाभिमुखश्च चन्द्ररविरुत् पैठीनसिः कौर्यवान् षट्त्रिस्तः शुभकृत्करालवदनः प्रीतश्च दूर्वाहुतौ दुर्गापूजनतः प्रसन्नहृदयः कुर्यात् सदा मङ्गलम् केतुर्जैमिनिगोत्रजः कुशसमिद्वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवान् याम्याननः शोभनः सन्तुष्टो गणनाथपूजनवशात् गङ्गादितीर्थप्रदः षट्त्रिस्तः शुभकृच्च चित्रिततनुः कुर्यात् सदा मङ्गलम् इति नवग्रहमङ्गलाष्टकं सम्पूर्णम्। अथ नवग्रह गायत्री। ॐ अश्वध्वजाय विद्महे पद्महस्ताय धीमहि तन्नः सूर्यप्रचोदयात्। ॐ पद्मध्वजाय विद्महे हेमरूपाय धीमहि तन्नश्चन्द्रप्रचोदयात्। ॐ वीरध्वजाय विद्महे विघ्नहस्ताय धीमहि तन्नो भौमप्रचोदयात्। ॐ गजध्वजाय विद्महे गृणिहस्ताय धीमहि तन्नो बुधप्रचोदयात्। ॐ वृषभध्वजाय विद्महे घृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ अश्वध्वजाय विद्महे धनुर्हस्ताय धीमहि तन्नो शुक्रप्रचोदयात्। ॐ काकध्वजाय विद्महे खड्गहस्ताय धीमहि तन्नो मन्दप्रचोदयात्। ॐ नागध्वजाय विद्महे पद्महस्ताय धीमहि तन्नो राहुः प्रचोदयात्। ॐ अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नः केतुः प्रचोदयात्। इति नवग्रह गायत्री सम्पूर्णम्। एकश्लोकी नवग्रहस्तोत्रम्। आरोग्यं प्रददातु नो दिनकरः चन्द्रो यशो निर्मलं भूतिं भूमिसुतः सुधांशुतनयः प्रज्ञां गुरुर्गौरवं कान्यः कोमलवाग्विलासमतुलं मन्दोमुदं सर्वदा राहुर्बाहुबलं विरोधशमनं केतुः कुलस्योन्नतिम्। श्रीमध्वादिराजपूज्यचरणाविरचितं नवग्रहस्तोत्रम्। भास्वन्मे भासयेत्तत्त्वं चन्द्राश्चाह्लादकृत् भवेत् मङ्गलो मङ्गलं दद्यात् बुधश्च बुधदां दिशेत् गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत् शनिश्च सम्प्रापयतु केतुः केतुं जयेर्पयेत् राहुर्मे राहयेद्रोगं ग्रहाः सन्तु करग्रहाः नवं नवं ममैश्वर्यं दिशन्त्वेते नवग्रहाः शने दिनमने सूनो स्वने गगुणसन्मने अरिष्टं हर मे भीष्टं कुरु मा कुरु सङ्कटं हरेरनुग्रहार्थाय शत्रूणां निग्रहाय च वादिराज यदि प्रोक्तं गृहस्तोत्रं सदा पठेत् इति श्रीमद्वादिराजपूज्यचरणाविरचितं नवग्रहस्तोत्रं सम्पूर्णम्।
पीडाहरणनवग्रहस्तोत्रम् ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेज जगतां भयकृत्सदा वृष्टिकृद्धृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महाभक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी इति पीडाहरणनवग्रहस्तोत्रं सम्पूर्णम्। सूर्यः शौर्यमथेन्दुरुच्च पदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च कुरुतां शुक्रं सुखं शंशनिः राहुर्बाहुबलं करोति विपुलं केतुः कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु भवतां सर्वे प्रसन्नाग्रहाः जपाकुसुमसंकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तन्नमामि शनैश्चरम् अर्धगायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसंकाशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रो विघ्नशान्ति भविष्यति फलश्रुतिः नरनारी नृपाणां च भवेत् दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाः पेटाः तस्कराग्निसमुद्भवाः ताः सर्वा प्रशमं यान्ति व्यासो ब्रूते न संशयः इति नवग्रहस्तोत्रं सम्पूर्णम्। श्री नवग्रहमङ्गलाष्टकम् भास्वानर्कसमिच्च रक्तकिरणसिंहाधिपः काश्यपो गुर्विन्द्वोश्च कुजस्य मित्रमरिखस्त्रिस्तः शुभौ प्राङ्मुखः शत्रुर्भार्गवसौरयोः प्रियगुडः कालिङ्गदेशाधिपः मध्ये वर्तुलमण्डले स्थितियुतः
कुर्यात् सदा मङ्गलम् चन्द्रः कर्कटकप्रभुः सितरुचिः चात्रेयगोत्रोद्भवः चाग्नेये चौदरश्रगो परमुखः गौर्यर्चया तर्पितः षट्सप्ताग्निदशाद्यशोभनफलः अशत्रुर्बुधार्कप्रियः सौम्यो यामुणदेशपर्णजसमित् कुर्यात् सदा मङ्गलम् भौमो दक्षिणदिक्त्रिकोणनिलयो अवन्तीपतिः खातिरः प्रीतो वृश्चिकमेषयोरधिपतिः गुर्वर्कचन्द्रप्रियः ज्ञारिषट्त्रिशुभप्रदश्च वसुधा दाता गुहाधीश्वरः भारद्वाजकुलोद्भवो ऋणरुचिः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्मुखः समिधपामार्गोत्रिगोत्रोद्भवः बाणेशानगतः सुकृद्रविसितो वैरीकृतानुष्णुरुक् कन्यायुग्मपतिर्दशाष्टमचतुः षण्नेत्रगः शोभनो विष्णुराधनतर्पितो मगधपः कुर्यात् सदा मङ्गलम् जीवश्चोत्तरतिङ्मुखोत्तरककुब् जातोऽङ्गिरो गोत्रतः पीतोऽश्वत्थसमिच्छ सिन्ध्वतिपतिः चापर्क्षमीनाधिपः सूर्येन्दुक्षितिजप्रियसितबुधारातिः समो भानुजे सप्तापत्यतपोर्थकः शुभकरः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजस्सितरुचिः पूर्वाणनः पूर्वदिक् काम्बोजाधिपतिस्तुला वृषभपश्चौदुम्बरैस्तर्पितः सौम्यार्क्यो सुकृदम्बिका स्तुतिवशात् प्रीतोऽर्कचन्द्राहितो नारी भोगकरः शुभो भृगुसुतः कुर्यात् सदा मङ्गलम् सौरिः कृष्णरुचिश्च पश्चिममुखः सौराष्ट्रपः काश्यपः नाथः कुम्भमृगर्क्षयो प्रियसुकृत् शुक्रज्ञयोर्गृध्रगः षट्त्रिस्तः शुभदो शुभो तनुगतिः चापाकृतौ मण्डले सन्तिष्ठन् चिरजीवतादिफलदः कुर्यात् सदा मङ्गलम् राहुर्बर्बरदेशपो निरृतौ कृष्णाङ्कशूर्पासनो यां याशाभिमुखश्च चन्द्ररविरुत् पैठीनसिः कौर्यवान् षट्त्रिस्तः शुभकृत्करालवदनः प्रीतश्च दूर्वाहुतौ दुर्गापूजनतः प्रसन्नहृदयः कुर्यात् सदा मङ्गलम् केतुर्जैमिनिगोत्रजः कुशसमिद्वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवान् याम्याननः शोभनः सन्तुष्टो गणनाथपूजनवशात् गङ्गादितीर्थप्रदः षट्त्रिस्तः शुभकृच्च चित्रिततनुः कुर्यात् सदा मङ्गलम् इति नवग्रहमङ्गलाष्टकं सम्पूर्णम्। अथ नवग्रहगायत्री। ॐ अश्वध्वजाय विद्महे पद्महस्ताय धीमहि तन्नः सूर्यप्रचोदयात्। ॐ पद्मध्वजाय विद्महे हेमरूपाय धीमहि तन्नश्चन्द्रप्रचोदयात्। ॐ वीरध्वजाय विद्महे विघ्नहस्ताय धीमहि तन्नो भौमप्रचोदयात्। ॐ गजध्वजाय विद्महे गृणिहस्ताय धीमहि तन्नो बुधप्रचोदयात्। ॐ वृषभध्वजाय विद्महे घृणिहस्ताय धीमहि
तन्नो गुरुः प्रचोदयात्। ॐ अश्वध्वजाय विद्महे धनुर्हस्ताय धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ काकध्वजाय विद्महे खड्गहस्ताय धीमहि तन्नो मन्दः प्रचोदयात्। ॐ नागध्वजाय विद्महे पद्महस्ताय धीमहि तन्नो राहुः प्रचोदयात्। ॐ अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नः केतुः प्रचोदयात्। इति नवग्रह गायत्री सम्पूर्णम्। भास्वानर्कसमिच्च रक्तगिरणसिंहाधिपः काश्यपो गुर्विन्द्वोश्च कुजस्य मित्रमरिखस्त्रिस्तः शुभौ प्राङ्मुखः शत्रुर्भार्गवसौरयोः प्रियगुणः कालिङ्गदेशाधिपः मध्ये वर्तुलमण्डले स्थितियुतः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटकप्रभुः सितरुचिः चात्रेयगोत्रोद्भवः चाग्नेये चौदरश्रगो परमुखः गौर्यर्चया तर्पितः षट्सप्ताग्निदशाद्यशोभनफलः अशत्रुर्बुधार्कप्रियः सौम्यो यामुणदेशपर्णजसमित् कुर्यात् सदा मङ्गलम्। भौमो दक्षिणदिक्त्रिकोणनिलयो अवन्तीपतिः खातिरः प्रीतो वृश्चिकमेषयोरधिपतिः गुर्वर्कचन्द्रप्रियः ज्ञारिषट्त्रिशुभप्रदश्च वसुधा दाता गुहाधीश्वरः भारद्वाजकुलोद्भवो ऋणरुचिः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिधपामार्गोत्रिगोत्रोद्भवः बाणेशानगतः सुहृद्रविसितो वैरीकृतानुष्णुरुक् कन्यायुग्मपतिर्दशाष्टमचतुः षण्नेत्रगः शोभनो विष्णुराधनतर्पितो मगधपः कुर्यात् सदा मङ्गलम्। जीवश्चोत्तरतिङ्मुखोत्तरककुब् जातोऽङ्गिरो गोत्रतः पीतोऽश्वत्थसमिच्च सिन्ध्वतिपतिः चापर्क्षमीनाधिपः सूर्येन्दुक्षितिजप्रियसितबुधारातिः समो भानुजे सप्तापत्यतपोर्थकः शुभकरः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजस्सितरुचिः पूर्वाणनः पूर्वदिक् काम्बोजाधिपतिस्तुला वृषभपश्चौदुम्बरैस्तर्पितः सौम्यार्क्योः सुकृदम्बिका स्तुतिवशात् प्रीतोऽर्कचन्द्राहितो नारीभोगकरः शुभो भृगुसुतः कुर्यात् सदा मङ्गलम्। सौरिः कृष्णरुचिश्च पश्चिममुखः सौराष्ट्रपः काश्यपः नाथः कुम्भमृगर्क्षयो प्रियसुकृत् शुक्रज्ञयोर्गृध्रगः षट्त्रिस्तः शुभदो शुभो तनुगतिः चापाकृतौ मण्डले सन्तिष्ठन् चिरजीवतादिफलदः कुर्यात् सदा मङ्गलम्। राहुर्बर्बरदेशपो निरृतौ कृष्णाङ्कशूर्पासनो यां याशाभिमुखश्च चन्द्ररविरुत् पैठीनसिः कौर्यवान् षट्त्रिस्तः शुभकृत्करालवदनः प्रीतश्च दूर्वाहुतौ दुर्गापूजनतः प्रसन्नहृदयः कुर्यात् सदा मङ्गलम्। केतुर्जैमिनिगोत्रजः कुशसमिद्वायव्यकोणे स्थितः चित्राङ्गध्वजलाञ्छनो हि भगवान् याम्याननः शोभनः
सन्तुष्टो गणनाथपूजनवशात् गङ्गादितीर्थप्रदः षट्त्रिस्तशुभगृच्च चित्रिततनुः कुर्यात् सदा मङ्गलम् इति नवग्रहमङ्गलाष्टकं सम्पूर्णम्।